इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी वैश्विक स्वास्थ्य व्यवस्थायां परिष्काराय प्रयासेभ्यः भारतपक्षतः समर्थनं व्यक्तीकृतवान्। देशे अधुनावधि एकत्रिंशल्लक्षोत्तर पञ्चविंशति कोटितोऽधिकानि कोरोना प्रतिरोधि सूच्यौषधानि प्रदत्तानि सन्ति। दिल्ली प्रदेशस्य मुख्यमन्त्रिणा अरविन्द केजरीवालेन राजधान्यां पूर्णपिधानात्मक प्रतिबन्धेष् इतोऽपि शिथिलता प्रदत्तास्ति। चरणबद्धरीत्या शिथिलता दानाय नूतनाः दिङ्निर्देशाः सन्ति विज्ञापिताः। कोविड सम्बद्ध वस्तुषु जीएसटी प्रतिशततायां च्युतेः अवधिः सितम्बर मासं यावत् वर्धापितः। अपि च भारोत्तोलने 17-2000 ख्रिष्टाब्दे विश्वस्य प्रथमतमया क्रीडिकया मीराबाई चान्वा महिलासु 49 किलोग्रामात्मके भारवर्गे टोक्यो ओलम्पिकाय न्यूनतमा चयनात्मिकी योग्यता अर्जिता। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तः भवत्यश्चापि यथा योग्यं सूच्यौषधं स्वीकृत्य अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि समवधानता अपि। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्रमोदी भविष्यति महामारीणां निदानाय वैश्विक एकतायाः नेतृत्वस्य एकत्वस्य च समावाहनं कुर्वन् लोकतान्त्रिक पारदर्शी समाजस्य विशेषोत्तरदायित्वे बलं प्रदत्तवान्। जी सप्त शिखर सम्मेलनस्य सत्रं दृश्यश्रव्यमाध्यमेन सम्बोधयन् श्रीमान् मोदी अवोचत् यत् अनेन सम्मेलनेन निखिलमपि विश्वं प्रति एका धरा एकं स्वास्थ्यम् इति सन्देशः गच्छेत्। प्रधानमन्त्रिणा एतां महामारीं विरुध्य भारतीय समाजस्य दृष्टिकोणम् अपि वर्णितम्, यस्मिन् हि समाजस्य प्रत्येकं पक्षः स्वयोगदानम् अयच्छत्। प्रधानमन्त्री कोरोना संक्रमितानां सम्पर्कानां परिज्ञानाय सूच्यौषधीकरण प्रबन्धने भारतीय प्राविधिक माध्यमानां सफलोपयोगस्य चर्चां कृतवान्। प्रधानमन्त्री उक्तवान् यत् भारतम् अन्य विकासशील देशैः सार्धं स्वानुभवं विशेषज्ञतां च वितरितुं सज्जम् अस्ति। प्रधानमन्त्री नरेन्द्रमोदी वैश्विक स्वास्थ्य व्यवस्थायां परिष्काराय प्रयासेभ्यः भारतपक्षतः समर्थनाय प्रतिबद्धतां व्यक्तीकृतवान्। तेन विश्व स्वास्थ्य संघटने जी सप्त देशेभ्यः कोविड सम्बद्ध प्रौद्योगिकीं बौद्धिक सम्पदधिकाराणां परिक्षेत्रात् मुक्तां स्थापितुं दक्षिण अफ्रीकायाः प्रस्तावे समर्थनं याचितम्। सूत्रैः ज्ञापितं यत् ऑस्ट्रेलिया प्रभृतिभिः अन्यैः देशैः अपि अस्य प्रस्तावस्य पूर्णं समर्थनं कृतम्। जी सप्त शिखर सम्मेलनस्य अस्य सत्रस्य विषयः आसीत् उत्तम स्वास्थ्य व्यवस्था तथा च अनया कोविड महामारीतः सम्पूर्ण विश्वस्य रक्षणम्, अपि च भविष्यत्काले एतादृशीनां महामारीणां विरुद्धं प्रतिरोधक व्यवस्था निर्माणस्य उपायेषु विशेष चर्चा जाता। प्रधानमन्त्री अद्य जी सप्त शिखर सम्मेलने अन्तिमे दिने सत्रद्वयं सम्बोधयिष्यति। देशे अधुनावधि 31.5 कोटितोऽधिकानि कोरोना प्रतिरोधि सूच्यौषधानि प्रदत्तानि सन्ति। स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् ह्यः 84,000+ संख्याकानि सूच्यौषधानि प्रदत्तानि। एतेषु 31,00,000+ सूच्यौषधानि पप्रथम सूच्यौषधित्वेन, अपि च प्रायशः 80,000+ सूच्यौषधानि द्वितीय सूच्यौषधत्वेन जनेभ्यः प्रदत्तानि। देशे विश्वस्य बृहत्तमं सूच्यौषधीकरणाभियानम् अस्मिन् वर्षे जनवरी मासात् प्रारब्धम्। मन्त्रालयेन विज्ञापितं यत् 18-44 वयस्समूहस्य प्रायशः 4 कोटितोऽधिकैः जनैः प्रथमं सूच्यौषधं प्राप्तम्। मन्त्रालयानुसारि बिहार, दिल्ली, गुजरात, हरियाणा, कर्नाटक, महाराष्ट्र, मध्यप्रदेश, राजस्थान, तमिलनाडु, तेलंगाना, उत्तरप्रदेश, ओडिशा, पश्चिम बंगाल राज्येषु च 18-44 वयस्समूहस्य
प्रायशः 10 लक्षाधिकेभ्यः जनेभ्यः सूच्यौषधम् अस्ति प्रदत्तम्। दिल्लीप्रदेशस्य मुख्यमन्त्रिणा अरविन्द केजरीवालेन राजधान्यां पूर्णपिधानात्मक प्रतिबन्धेष् इतोऽपि शिथिलता प्रदत्ता अस्ति। चरणबद्धरीत्या शिथिलतादानाय नूतनाः दिङ्निर्देशाः सन्ति विज्ञापिताः। नूतन दिङ्निर्देशानुसारि सर्वाणि आपणानि उद्घटितानि भविष्यन्ति। एकस्मिन् वार्ताहरसम्मेलने मुख्यमन्त्री अकथयत् यत् श्वस्तनात् अर्धक्षमतया सह खाद्यविपण्यः उद्घटितुं शक्ष्यन्ते। मौलाख्याः बृहद्विपण्यः प्रातः 10 वादनात् रात्रौ 8 वादनं यावत् उद्घटितुं पार्यन्ते। धार्मिकस्थलानि उद्घटितुं शक्ष्यन्ते, परं श्रद्धालवः अपि आगच्छेयुः इत्यस्य अनुमतिः नास्ति। केजरीवालेन घोषणा कृता यत् साप्ताहिक आपणानि उद्घटितानि स्युरिति अस्ति अनुमतिः, परं एकस्मिन् जोनाख्ये मण्डले एकमेव सार्वजनिक बृहद् वैवाहिकादि स्थलेषु आयोजनस्य नास्ति अनुमतिः। विवाहादीनि आयोजनानि गृहे एव आयोजितानि भविष्यन्ति। तथैव अन्तिमाख्ये 16तमे संस्कारे अपि 20 जनाः एव स्थातुं शक्ष्यन्ति। वस्तु सेवा कर परिषद कोविड चिकित्सा उपकरणेषु औषधेष् च जीएसटी च्युतेः अवधिवर्धापनाय संघटित मन्त्रिसमूहस्य आधिक्येन वार्ताभ्यः स्वीकृतिं प्रदत्तवदस्ति। वित्तमन्त्री निर्मला सीतारमणः नवदिल्ल्यां वार्ताहरान् समसूचयत् यत् परिषद एण्टीफंगल औषधे एम्फोटेरिसिन बी इत्यस्मिन्, एण्टीवायरल औषधे टोसिलीजुमैब इत्यस्मिन् च वस्तु सेवाकरे पूर्णतया च्युतिं दातुं सहमतम् अस्ति। वित्तमन्त्रिणी उक्तवती यत् महत्वपूर्ण औषधेष् कोविड रोगिणां चिकित्सायां प्रयुज्यमाने रेमडेसिविर सूच्यौषधे अपि वस्तु सेवाकरः 5% कृतम् अस्ति। स्वास्थ्यमन्त्रालय द्वारा स्वीकृतं एण्टीकोगुलेंट औषधं हेपारिन इत्यस्मिन् अपि च अन्येष् औषधेष् अपि वस्तु सेवाकरः न्यूनीकृत्य 5% कृतम् अस्ति। वस्तु सेवाकर परिषद कोविड सम्बन्धित उपकरणेष् औषधेष् च जीएसटी च्युतेः समय सीमां अस्य वर्षस्य सितम्बर मासं यावत् वर्धापितवत् अस्ति। संस्कृतवार्ताः इदानीम् आकाशवाणीतः प्रसार्यन्ते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अखिलेऽपि देशे ह्यः गतेष् एकसप्तति दिवसेष् न्यूनतमानि कोरोना संक्रमण प्रकरणानि पुष्टिंगतानि। देशे कोविडतः स्वस्थतामिति नितरां वर्धते, अपि च कोरोना रोगिणां संख्या निरन्तरं अपक्षीयते। गतास् 24 होरास् सम्पूर्णे देशे केवलं 80,000 प्रकरणानि पुष्टिंगतानि। या संख्या हि गतेष् एकसप्तति दिवसेष् न्यूनतमा वर्तते। ह्यः 32,000+ जनाः कोरोनातः मुक्ताः जाताः। स्वास्थ्यमन्त्रालयानुसारि अधुना पर्यन्तं 80,00,000+ जनाः कोरोनातः आरोग्यम् आप्तवन्तः। केन्द्रसर्वकारः राज्यानाम् उद्योगजगतश्च सहयोगेन कोरोनायाः द्वितीयलहर्यावधौ स्वास्थ्यसुविधाः नैरन्तर्येण सुदृढतमं कुर्वन्नस्ति। चिकित्सकीय प्राणवायोः आपूर्ति वर्धनाय देशे स्वास्थ्य क्षेत्रीय संरचनां च सुदृढयितुं केन्द्रेण नैकाः परियोजनाः समारब्धाः सन्ति। अधुना क्रीडा वार्ताः। भारोत्तोलने 17-2000 ख्रीष्टाब्दे विश्वस्य प्रथमतमया क्रीडिकया मीराबाई चान्वा महिलास् 49 किलोग्रामात्मके भारवर्गे टोक्यो ओलम्पिकाय न्यूनतमा चयनात्मिकी योग्यता अर्जिता। अन्ताराष्ट्रिय भारोत्तोलन महासंघेन घोषणा कृतास्ति यत् मीराबाईना स्वस्य वैश्विक अंकक्रमाधारेण एषा योग्यता समुपार्जिता। मणिपुरस्य 26-वर्षीया मीराबाई चानू महिलानां 49 किलोग्राम वर्गे द्वितीय स्थाने अस्ति। अन्ताराष्ट्रिय भारोत्तोलन महासंघस्य नियमानुसारि प्रत्येकं 14 भारवर्गेभ्यः शीर्षस्थाः 8 क्रीडकाः टोक्यो ओलम्पिक क्रीडा कुम्भे प्रतिभागितां कर्तुं शक्ष्यन्ति। इति वार्ताः।